अथ श्रीगोपालसहस्रनाम स्तोत्रम्। पार्वती उवाच। कैलासशिखरे रम्ये गौरी पृच्छति शङ्करं। ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः। त्वमेव पूज्यसे लोकैर्ब्रह्म विष्णुरादिभिः। नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर। आश्चर्यमिदमत्यन्त जायते मयि शङ्कर। तत्प्राणेश महाप्राज्ञ संशयं छिन्दि मे प्रभो। श्रीमहादेव उवाच। धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे। रहस्यातिरहस्यञ्च यत् पृच्छसि वरानने। स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि। गोपनीयं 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 प्रयत्नतः। दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत्। इदं रहस्यं परमं पुरुषार्थप्रदायकम्। धनरत्नौघमाणिक्य तुरङ्गमगजादिकं ददाति स्मरणादेव महामोक्षप्रदायकम्। तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये। योऽसौ निरञ्जनो देवश्चित्स्वरूपी जनार्दनः। संसारसागरोत्तार कारणाय सदा नृणाम्। श्रीगङ्गाद्रवरूपेण त्रैलोक्यं व्याप्य तिष्ठति। ततो लोका महामूढा विष्णुभक्तिं विवर्जिताः। निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः। निरञ्जनो निराकारो भक्तानां प्रीतिकारकः। वृन्दावनविहाराय गोपालं रूपमुद्वहन्। मुरलीवादनाधारी राधायै प्रीतिवाहनम्। अंशांशेभ्यः समुन्मूल्य पूर्णरूपः कलायुतः। श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोधतः। धरणीरूपिणी मात्री यशोदानन्ददायकः। द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः। ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी। जातो वन्यां मुकुन्दोऽपि मुरलीवेदरेचिका। तया सार्धं वचः कृत्वा ततो जातो महीतले। संसारसारसर्वस्वं श्यामलं महदुज्ज्वलम्। एतज्ज्योतिरहं वन्द्यं चिन्तयामि सनातनं। गौरतेजो विनायस्तु श्यामतेजः समर्चयेत्। जपेद्वा ध्यायते वापि सा भवेत् पातकी शिवे। सा ब्रह्मासुरापि च स्वर्णस्तेयी च पञ्चमः। एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी। यस्माज्ज्योतिरभूद्वेधा राधा माधवरूपकम्। तस्मादिदं महादेवी गोपालेनैव भासितम्। दुर्वाससो मुनेर्मोहे कार्तिक्यां रासमण्डले। ततः पृष्टवती राधा सन्देहं भेदमात्मनः। निरञ्जनात् समुत्पन्नं मयाधीतं जगन्मयी।
श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च। ततो नारदतः सर्वे विरला वैष्णवा जनाः कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः सठाया कृपणायाथ दाम्भिकाया सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत्। अथ ध्यानम् कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकङ्करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपास्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमेन्दुवदनं बर्हावतंसप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपी नानयनोत्पलार्चिततनुं गोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे दिव्याङ्गभूषं भजे। अथ स्तोत्रम्। ॐ क्लीं श्रीदेवः कामदेवः कामबीजश्रोमणिः श्रीगोपालो महीपालः वेदवेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुः भर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महीचन्द्रः सर्वरीप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकः सुभावहः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकार्यकृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दाममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलारातिप्रयोजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो धीरापतिरुदारधीः
श्रीपतिः श्रीनिधिः श्रीमान् मापतिः पतिराजः वृन्दापतिः कुलग्रामी धाम ब्रह्म सनातनः रेवतीरमणो रामः प्रियश्चञ्चललोचनः रामायण शरीरोऽयं रामी रामः श्रियः पतिः सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः राधा राधयिता राधे राधा चित्तप्रमोदकः राधा रति सुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्भोज षट्पदः राधा लिंगन सम्मोदो राधा नर्तन कौतुकः राधा संगति संप्रीतो राधा काम्य फलप्रदः वृंदापतिः कोकनिधिः कोकशोक विनाशनः चंद्रपतिश्चंद्रपतिश्चंद्रकोदंडभंजनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभंजनः वृषभानुभवो भावी काश्यपिः करुणानिधिः कोलाहलो हलीहालो हेलीहलधर प्रियः राधा मुखाब्जमार्तण्डो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानन्दे वसुदेवोत्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधो मलः नागो नवाम्भो विरदो विरहो वरदो बली गोपथो विजयी विद्वान् सिपिविष्टः सनातनः परशुराम वचोग्राही वरग्राही श्रगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नीयशास्त्राता जराव्याधि विघातकः द्वारकावास तत्त्वज्ञो हुतासन वरप्रदः यमुना वेग संहारी नीलांबरधरः प्रभुः विभूषरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामनीभूतो वामनो वामनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानो दामबद्धाह्वयि समी भक्तानुकारी भगवान् केशवो बलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमली कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाक्षः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो
वीरो वारिधिबन्धनः खरदूषण संहारी संकेतपुरवासनः चन्द्रावलीपतिः कूलः केसी कंसवधोमलः माधवो मधुहा माधवी माधवी को माधवी विभुः मुञ्जाटवी गाहमानो धेनुकार्यधरात्मजः वंशी वटविहारी च गोवर्धन वनाश्रयः तथा तालवनोद्देशी भाण्डीरवन शङ्कः तृणावर्त कृपाकारी वृषभानुसुतापतिः राधा प्राण समो राधा वदनाब्ज मधुव्रतः गोपी रंजन दैवज्ञो लीला कमल पूजितः क्रीड़ा कमल संदोहो गोपिका प्रीति रंजनः रंजको रंजनो रंगो रंगी रंग महीरुहः कामः कामारि भक्तोऽयं पुराण पुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्म साक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवन वल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृत जगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च कश्यपस्य वरप्रदः शङ्खचूडवधोद्दामी गोपी रक्षण तत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजोजयः फाल्गुनः फाल्गुनसखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसरो भावो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम सौभाड्यो जलंधर विनाशनः सूरः सूर्यो मृतण्डश्च भास्करो विश्वपूजितः रविस्तमोहावहिनिश्च वाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महानाथो वृन्दानाथ विरोधकः प्रपंची पंचरूपश्च लता गुल्मश्च गोपतिः गंगा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गंडकी सरयूरजः राजसस्तामसः सत्त्वी सर्वांगी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः वंशी वंशीधरो लोक विलोको मोहनाशनः रवरावो रवो रावो बलो बालो बलाहकः शिवो रुद्रो नलो नीलो लांगुलीलांगुलाश्रयः पारदः पावनो हंसो हंसारूढ़ो जगत्पतिः मोहिनी मोहनो माया
महामाया महासुखी। वृषो वृषा कपिः कालः काली दमनकारकः। कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः। कोमलो वारुणी राजो जलजो जलधारकः। हारकः सर्वपापघ्नः परमेष्ठी पितामहः। खड्गधारी कृपाकारी राधारमण सुंदरः। द्वादशारण्य संभोगी शेषनागफणालयः। कामः श्यामः सुखः श्रीदः प्रियः प्रीदः पतिः कृती। हरिर्नारायणो नारो नरोत्तम इसुप्रियः। गोपाली चित्तहर्ता च कर्ता संसार तारकः। आदिदेवो महादेवो गौरी गुरुरनाश्रयः। साधुर्माधुर्विधुर्धाता त्राता क्रूरपरायणः। रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः। वनं वनी वनाध्यक्षो महाबन्धो महामुनिः। स्यमन्तक मणिप्राज्ञो विज्ञो विघ्न विघातकः। गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः। वर्धन्यो वर्धनो वर्धीं वर्धिष्णुः सुमुखप्रियः। वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः। गोपालरमणी भर्ता साम्बकुष्ठ विनाशनः। रुक्मणीहरणप्रेमा प्रेमी चन्द्रावलीपतिः। श्रीकर्ता विश्वभर्ता चा नारायण नरो बली। गणो गणपतिश्चैव दत्तात्रेयो महामुनिः। व्यासो नारायणो दिव्यो भव्यो भावुकधारकः। स्वः श्रेयः संशिवं भद्रं भावुकं भविकं शुभं। शुभात्मकः शुभाशास्ता प्रशस्तो मेघनादः। ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमः। कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः। कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः। नन्दो नन्दी महानादी मादी मादनकः किली। मिली हिली गिली गोली गोलो गोलालयो गुली। गुग्गुली मारकी साखी वटः पिप्पलकः कृती। मिलेच्छः कालहर्ता च यशोदा यस एव च। अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः। हंसो नारायणो नीलो लीनो भक्तिपरायणः। जानकी वल्लभो रामो विरामो विसनासनः। सह भानुर्महाभानुर्वीरभानुर्महोदधिः। समुद्रोब्धिकूपारः पारावारः सरित्पतिः। गोकुलानन्दकारी च प्रतिज्ञा परिपालकः। सदा रामः कृपारामो महारामो धनुर्धरः। पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः। कम्बलास्वतरो रामो रामायण प्रवर्तकः। द्यौर्दिवो दिवसो दिव्यो भव्यो भावि भयापहः। पार्वती भाग्य सहितो भर्ता लक्ष्मी विलासवान। विलासी साहसी सर्वी गर्वी गर्वितलोचनः। मुरारिर्लोक धर्मयज्ञो जीवनो जीवनान्तकः। यमो यमारिर्यमनो
यामी याम विधायकः वांसुली पांसुली पांसुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभु मणिर्दिनमणिश्चैव केदारो बदरीश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवतीसुतः अमरारिनिहन्ता च सुधा सिन्धुविधूदयः चन्द्रो रविः शिवः शूलिः चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः हृषीकेशः पीतवासा वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीतासनो विभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः सार्ङ्गपाणिश्चतुर्भुजः गदाधरः सुरातिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः सौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीम साहसो बहुविक्रमः सकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारिर्नृकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेय प्रभु प्राज्ञो प्रतर्क्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दैव्यो दैवज्ञो देवसंस्तुतः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततमो गोपिका परिवेष्टितः फुल्लारविन्दनयनश्चाणूरान्ध्रनिषूदनः इन्दीवरदलश्यामो बर्हिबर्हावतंसकः मुरलीनिनदहलादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रो
युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारीप्रियो दान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधाम तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरसंहारी मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्य भीकरो यदुशेखरः जरासन्धकुलध्वंसी कंसाराती सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्य भामा जाम्बवती प्रियः मित्रमिन्दानाग्नजिती लक्ष्मणा समुपासितः सुधाकरकुले जातो नन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकापट्टनस्थितः भद्रासुरसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्य नायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवाक् सत्यविक्रमः सत्यव्रतः सत्यरतः सत्यधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तवत्स्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेया प्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी
सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेय रथोजयी अव्याहत बलैश्वर्य संपन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत्पङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीतः चतुर्वर्गफलप्रदः सुषुम्ना मार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राण साक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डलीसमुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तः सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनाव्रतोऽनन्तो वृन्दावनसमाश्रयः गोपालकामनीजारश्चोरजारशिखामणिः परं ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः ज्ञानविज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताभीष्टप्रदः सर्व भक्ताघौघनिकृन्तनः अपार करुणा सिन्धुर्भगवान् भक्ततत्परः अथ फलस्तुतिः इति श्रीराधिकानाथ सहस्रनाम कीर्तितं स्मरणात् पापराशीनां खण्डनं मृत्युनाशनं वैष्णवानां प्रियकरं महारोगनिवारणं ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा परद्रव्यापहरणं परद्वेषसमन्वितं मानसं वाचिकं पापं यत् पापं कायसम्भवं सहस्रनाम पठनात् सर्वं नश्यति तत्क्षणात् महादारिद्र्ययुक्तोऽपि वैष्णवो विष्णुभक्तिमान् कार्तिक्यां यः पठेद्रात्रौ शतमष्टोत्तरं क्रमात् पीताम्बरधरो धीमान् सुगन्धैः पुष्पचन्दनैः पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च राधाध्यानाङ्कितो धीरो वनमाला विभूषितः शतमष्टोत्तरं देवी पठेन्नामा सहस्रकं चैत्रे शुक्ले च कृष्णे च कुहु संक्रांतिवासरे पठितत्यं प्रयत्नेन
त्रैलोक्यं मोहयेत् क्षणात्। तुलसीमालया युक्तो वैष्णवो भक्ति तत्परः। रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठेन्नाम सहस्रं च ततः सिद्धिमवाप्नुयात्। महानिशायां सततं वैष्णवो यः पठेत् सदा देशान्तर्गता लक्ष्मीस्तमायाति न संशयः। त्रैलोक्ये च महादेवी सुन्दर्यः काममोहिताः मुग्धाः स्वयं सभायान्ति वैष्णवं च भजन्ति च। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। गुर्विणी जनयेत् पुत्रं कन्या विदन्ति सत्पतिं। राजानो वश्यतां यान्ति किं पुनः क्षुद्रमानवाः। सहस्रनाम श्रवणात् पठनात् पूजनात् प्रिये धारणात् सर्वमाप्नोति वैष्णवो नात्र संशयः। वंशी वटे चान्यवटे तथा पिप्पलकेऽथवा कदम्बपादपतले गोपालमूर्तिसन्निधौ यः पठेद् वैष्णवो नित्यं स याति हरिमन्दिरम्। कृष्णेनोक्तं राधिकायै मयि प्रोक्तं पुरा प्रिये। नारदाय मया प्रोक्तं नारदेन प्रकाशितं मया त्वयि प्रोक्तमेतत् सुदुर्लभम्। गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चन। शठाया पापिने चैव लम्पटाया विशेषतः। न दातव्यं न दातव्यं न दातव्यं कदाचन। देयं शिष्याय शान्ताय विष्णुभक्तिरताय च। गोदान ब्रह्मयज्ञादेर्वाजपेय शतस्य च। अश्वमेध सहस्रस्य फलं पाठे भवेद्ध्रुवम्। मोहनं स्तम्भनं चैव मारणोच्चाटनादिकम्। यद्यद् वाञ्छति चित्तेन तत्तत् प्राप्नोति वैष्णवः। एकादश्यां नरः स्नात्वा सुगन्धिद्रव्यतैलकैः आहारं ब्राह्मणे दत्त्वा दक्षिणां स्वर्णभूषणं। तत आरम्भकर्तास्य सर्वं प्राप्नोति मानवः। शतावृत्तं सहस्रं च यः पठेद् वैष्णवो जनाः श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात्। यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति। न मारी न च दुर्भिक्षं नोपसर्ग भयं क्वचित्। सर्पादिभूतयक्षाद्या नश्यन्ति चात्र संशयः। श्रीगोपालो महादेवी वसेत्तस्य गृहे सदा। गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितम्। इति श्रीगोपाल सहस्रनाम स्तोत्रम्।